अधुना अन्वयरचनां परिशीलयामः। अग्रिमः श्लोकः अस्ति भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिर्जयद्रथः। पदविभागः एवमस्ति भवान् भीष्मः च कर्णः च कृपः च समितिञ्जयः अश्वत्थामा विकर्णः च सौमदत्तिः जयद्रथः। अत्र भीष्मश्च कर्णश्च कृपश्च विकर्णश्च सौमदत्तिर्जयद्रथः इत्यत्र च सन्धिः अस्ति। विभागं कुर्मः चेत् भीष्मः च कर्णः च कृपः च विकर्णः च सौमदत्तिः जयद्रथः इति भवति। अत्र विशेषतया वाक्यविश्लेषणं किमपि करणीयं नास्ति, यतः च इत्येतत् अव्ययं विना अन्यानि सर्वाणि अपि प्रथमाविभक्त्यन्तरूपाणि सन्ति। इदानीम् अस्य श्लोकस्य अन्वयरचनां कुर्मः। अस्ति इति क्रियापदम् अध्याहर्तव्यं, मनसि स्थापनीयम् एकं क्रियापदम्। अस्ति, कः अस्ति? भवान् अस्ति। पुनः कः अस्ति? भीष्मः अस्ति। पुनः कः अस्ति? कर्णः अस्ति। पुनः कः अस्ति? कृपः अस्ति। कृपस्य एकं विशेषणं दर्शितमस्ति, अतः प्रश्नः करणीयः कीदृशः कृपः? समितिञ्जयः कृपः। पुनः कः अस्ति? अश्वत्थामा अस्ति। पुनः कः अस्ति? विकर्णः अस्ति। पुनः कः अस्ति? सौमदत्तिः अस्ति। पुनः कः अस्ति? जयद्रथः अस्ति। अस्य श्लोकस्य तात्पर्यम् एवमस्ति। दुर्योधनः द्रोणाचार्यं वदति अस्माकं सैन्ये भवान् अस्ति, भीष्माचार्यः अस्ति, मम मित्रं कर्णः अस्ति, कृपाचार्यः अपि अस्ति। कीदृशः कृपाचार्यः? समितिञ्जयः, युद्धे जयं प्राप्नोति तादृशः कृपाचार्यः। अश्वत्थामा द्रोणपुत्रः, भवतः पुत्रः अश्वत्थामा अस्ति। विकर्णः अस्ति। सोमदत्तस्य पुत्रः सौमदत्तिः अस्ति। दुश्शलायाः पतिः जयद्रथः अस्ति। एवं मम सैन्येपि बहवः महारथाः सन्ति। अग्रिमं श्लोकं पठामः। अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अत्र श्लोके कोऽपि सन्धिः नास्ति, अतः पृथक् पदविभागः दर्शितः नास्ति। इदानीं वाक्यविश्लेषणं कुर्मः। प्रथमाविभक्त्यन्तानि रूपाणि सर्वाणि बहुवचनान्तानि एवं सन्ति। अन्ये बहवः शूराः त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। सप्तमी विभक्त्यन्तम् एकं रूपमस्ति मदर्थे, च इति एकम् अव्ययम् अस्ति। इदानीम् अन्वयरचनां परिशीलयामः। सन्ति इति क्रियापदम् अध्याहर्तव्यं, यतः श्लोके क्रियापदं नास्ति। सन्ति, के सन्ति? अन्ये बहवः सन्ति। कीदृशाः अन्ये? शूराः अन्ये। पुनः कीदृशाः? त्यक्तजीविताः। कस्यार्थे त्यक्तजीविताः? मदर्थे त्यक्तजीविताः। द्वितीयं वाक्यमपि अस्ति।
तत्रापि सन्ति इति क्रियापदम् अध्याहर्तव्यं। के सन्ति? सर्वे सन्ति। कीदृशाः सर्वे? नानाशस्त्रप्रहरणाः। पुनः कीदृशाः? युद्धविशारदाः। दुर्योधनः पुनः आचार्यं द्रोणं वदति, इदानीं मया यानि नामानि उक्तानि तान् विहाय अन्येपि बहवः शूराः अत्र सम्मिलिताः सन्ति। ते सर्वेपि मम निमित्तं प्राणान् समर्पयितुम् उत्सुकाः सन्ति। अतः सः प्रयोगं करोति, त्यक्तजीविताः, स्वजीवितम् अपरिगणयन्तः आगताः सन्ति एते। एते सर्वेपि युद्धे विशारदाः, कुशलाः, तथैव नानाशस्त्रप्रहरणाः, नानाविधानां शस्त्राणां प्रयोगे कुशलाः सन्ति। एतादृशाः सर्वेपि मम सैन्ये सन्ति। ततः अग्रिमं श्लोकं परिशीलयामः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितं। पदविभागः एवमस्ति। अपर्याप्तं तत् अस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तु इदम् एतेषां बलं भीमाभिरक्षितं। तत् अस्माकं भीष्म अभिरक्षितं तु इदं भीम अभिरक्षितम् इत्यत्र सन्धिः अस्ति। वाक्यविश्लेषणं कुर्मः। अत्र अस्ति इति क्रियापदं द्विवारम् अस्माभिः अध्याहर्तव्यं। प्रथमाविभक्त्यन्तरूपाणि सन्ति अपर्याप्तं तत् बलं भीष्माभिरक्षितम् इति एकवारं, पुनः पर्याप्तम् इदं बलं भीमाभिरक्षितम् इति। षष्ठी विभक्तिः द्विवारं प्रयुक्ता अस्ति। अस्माकम् एतेषाम् अव्ययम् अस्ति तु इति। अस्ति इति क्रियापदं द्विवारम् अध्याहर्तव्यम् इति उक्तमस्ति। अतः अन्वयरचनायां वाक्यद्वयं वक्तव्यं भवति। प्रथमं वाक्यम् एवं भवति, अस्ति। किम् अस्ति? बलम् अस्ति। तत् बलम् अस्ति। कीदृशं बलम्? अपर्याप्तं बलम्। पुनः कीदृशं बलं? भीष्माभिरक्षितं बलं। तच्च बलं केषां बलम्? अस्माकं बलम् अस्ति। एकं वाक्यं समाप्तं। पुनः द्वितीयं वाक्यं भवति, अस्ति। क्रियापदम् अध्याहर्तव्यं। किम् अस्ति? इदं बलम् अस्ति। कीदृशम् अस्ति इदं बलं? पर्याप्तम् अस्ति। पुनः कीदृशं बलं? भीमाभिरक्षितम् अस्ति। इदं केषां बलम्? एतेषां, नाम पाण्डवानाम् इदं बलम् अस्ति। श्लोकस्य तात्पर्यम् एवमस्ति। दुर्योधनः वदन्नस्ति, अस्माकं सेना महती अस्ति। वयं जानीमः, कुरुक्षेत्रयुद्धे कौरवाणां सेना 11 अक्षौहिणीमिता आसीत्। पाण्डवानां सेना 7 अक्षौहिणीमिता आसीत्। अतः दुर्योधनः वदन्नस्ति, अस्माकं सैन्यं यदस्ति एतद् अपर्याप्तं, नाम अपरिमितम् अस्ति, अत्यन्तं विशालम् अस्ति। एतेषां नाम पाण्डवानां सेना तु पर्याप्तम् अस्ति, नाम परिमितम् अस्ति। अस्माकं सेनायाः रक्षणं कः करोति? भीष्मः करोति। अतः भीष्मेण संरक्षितम् अस्माकं सैन्यम् अपरिमितम् अस्ति। पाण्डवानां सैन्यं
भीमेन अभिरक्षितमस्ति। अतः भीमेन अभिरक्षितं पाण्डवानां सैन्यं तु परिमितम् अस्ति। वस्तुतः अत्र अन्योपि अर्थः अस्ति। अपर्याप्तम् इत्युक्ते पूर्णतः न समर्थम् इत्यर्थः। अतः दुर्योधनः वदन् अस्ति, अस्माकं सैन्ये महती संख्या अस्ति, भीष्मेण एतद् सैन्यम् अभिरक्षितमस्ति, तथापि अस्माकं सैन्यम् अपर्याप्तम् इति मम भासते, सर्वसमर्थं नास्ति। किन्तु पाण्डवानां सैन्यं तु भीमेन अभिरक्षितमस्ति, तत् सैन्यं पर्याप्तं दृश्यते, नाम तदत्यन्तं समर्थमिव मम दृश्यते इति दुर्योधनः वदति। अतः दुर्योधनस्य आशयः अस्ति, यद्यपि अस्माकं सैन्यम् अपर्याप्तम् अपरिमितम् अस्ति, तथापि तत् समर्थम् इति मम न भासते।